ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु प्राग्वहतीयप्रकरणे अथवा ठगधिकारप्रकरणे स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र सप्तमः पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे सर्वादौ वयं सूत्रं पठितवन्तः उञ्छति इति। तत्र तद् उञ्छति इत्यस्मिन् अर्थे द्वितीयान्तात् प्रातिपदिकात् ठक् प्रत्ययः भवति। बदनानि उञ्छति बादरिकः इति उदाहरणं तत्र साधितं। ततः परं रक्षति इति सूत्रं पठितं। तद् रक्षति इत्यस्मिन् अर्थे द्वितीयान्तात् शब्दात् ठक् प्रत्ययः औत्सर्गिकः भवति। तत्र समाजं रक्षति सामाजिकः इति रूपं साधितं। ततः शब्ददर्दुरं करोति इत्यत्र तत् करोति इत्यस्मिन् अर्थे तत्र द्वितीयान्तात् शब्दशब्दात् दर्दुरशब्दात् च ठक् प्रत्ययः भवति। शब्दं करोति इति शाब्दिकः, दर्दुरं करोति इति च दार्दुरिकः इति रूपद्वयं तत्र अस्माभिः पठितं। ततः पक्षिमत्स्यमृगां हन्ति इति सूत्रम् अस्माभिः पठितम्। अत्र पक्षिवाचकाः शब्दाः अथवा पक्षिशब्दः, मत्स्यवाचकः शब्दः मत्स्यशब्दः अथवा मृगवाचकः शब्दाः अथवा मृगशब्दः च यः वर्तते तत्तत् शब्दात् द्वितीयान्तात् हन्ति इत्यस्मिन् अर्थे प्रत्ययः भवति। ठक् इति अस्माभिः पठितं। तत्र स्वरूपस्य पर्यायाणां विशेषाणां च अत्र ग्रहणं कर्तव्यं। मत्स्यपर्यायेषु तु मीनशब्दस्य एव ग्रहणं कर्तव्यम् इति सिद्धान्तपरकं वार्तिकद्वयं पठित्वा ततः पक्षिणः हन्ति पाक्षिकः, शाकुनिकः, मायूरिकः, मात्सिकः, मैनिकः, शाकुलिकः, मार्गिकः, हारिणिकः, सारङ्गिकः इत्यादीनि इमानि रूपाणि अस्माभिः तत्र साधितानि। ततश्च माथोत्तरपदपदव्यनुपदं धावति नैव, ततः पूर्वं परिपन्थं च तिष्ठति इति उदाहरणम् अस्माभिः साधितं। तत्र परिपन्थम् इति द्वितीयान्तात् तिष्ठति इत्यस्मिन् अर्थे हन्ति इत्यस्मिन् अर्थे च ठक् प्रत्ययः भवति इति। तत्र पन्थानं वर्जयित्वा व्याप्य वा तिष्ठति पारिपन्थिकश्चौरः इत्येकम् उदाहरणं साधितं। प्रकृत उदाहरणे च निपातनादेव पथिन् इति शब्दस्य पन्थादेशः अपि भवति। ततः परिपन्थं हन्ति इति विग्रहे पारिपान्थिकः इति अन्यदपि उदाहरणम् अस्माभिः तत्र साधितं। ततः अनन्तरं माथोत्तरपदपदव्यनुपदं धावति इति सूत्रम् अस्माभिः पठितं। तत्र माथोत्तरपदं किमपि भवति अथवा माथोत्तरशब्दस्वरूपं यद्वितीयान्तं भवति, अपि च पदवी इत्यस्मात् द्वितीयान्तात्, अनुपद इत्यस्मात् च द्वितीयान्तात् प्रातिपदिकात् धावति इत्यस्मिन् अर्थे तत्र औत्सर्गिकः ठक् प्रत्ययः भवति इति सूत्रस्य अर्थः दृष्टः। तत्र दण्डमाथः इति शब्दस्य अपि अर्थः दृष्टः। दण्डमाथं धावति दाण्डमाथिकः इति रूपं तत्र साधितम्। एवमेव पदवीं धावति पादविकः इति रूपं दृष्टम्। अनुपदं धावति इत्यत्र आनुपदिकः इति च रूपम् अस्माभिः अस्य सूत्रस्य दृष्टं। ततः परम् आक्रन्दाठ्ठञ्च इति तत्र सूत्रम् अस्माभिः अग्रिमं पठितं। तत्र आक्रन्द इत्यस्मात् शब्दात् ठञ् इति प्रत्ययः भवति, चात् ठक् इति प्रत्ययः अपि भवति।
आक्रन्दशब्दस्य अर्थः दृष्टः। यद् दुःखिनां रोदनस्थानं यद् भवति तत् आक्रन्द इत्युच्यते, आक्रन्दम् इत्युच्यते। तत् आक्रन्दं धावति यः सः आक्रन्दिकः भवति, आक्रन्दिकः भवति इति इदं तत्र उदाहरणान्तरम् अस्माभिः दृष्टं। ततः परं पदोत्तरपदं गृह्णाति इति सूत्रम् अस्माभिः दृष्टं। तत्र नाम तस्य अर्थः अस्माभिः दृष्टः। नाम पदोत्तरपदं यद्भवति अथवा पद इति शब्दः यस्य अन्ते भवति तादृशशब्दात् अपि द्वितीयान्तात् तद् गृह्णाति। नाम पदोत्तरपदं नाम तद् गृह्णाति इत्यस्मिन् अर्थे यथा तत्र पूर्वपद इति शब्दः स्वीकृतः, उत्तरपद इति च शब्दः स्वीकृतः, एतत् शब्दद्वयमपि तत्र पदोत्तरं वर्तते। अतः आभ्यां शब्दाभ्यां तत्र औत्सर्गिके ठकि सति पौरपदिकः औत्तरपदिकः इति रूपद्वयं क्रमशः अस्माभिः तत्र साधितम् इति एतावान् विषयः अस्माभिः गतपाठे पठितः। गतपाठे व्याख्यायाः च अन्ते पङ्क्तिः इत्थम् आसीत्। विग्रहवाक्ये यथा उत्तमर्णः नैव क्षन्तव्यः, वदामि। एवमासीत्। पदशब्दः उत्तरपदं यस्य तस्मात् द्वितीयान्तात् गृह्णाति इत्यर्थे ठक् स्यादित्यर्थः इति एवं रीत्या तत्र अर्थः अस्माभिः नाम एषा अन्तिमा पङ्क्तिः गतपाठस्य अन्ते पठिता। अयं तद्धितेषु प्राग्वहतीयप्रकरणस्य अथवा ठगधिकारप्रकरणस्य सप्तमः पाठः गतपाठः सम्पन्नः। अधुना तावत् अस्य प्राग्वहतीयप्रकरणस्य अथवा ठगधिकारप्रकरणस्य अष्टमः पाठः एषः आरब्धः भवति। तत्र अग्रिमं सूत्रम् अधुना अस्माभिः आरभ्यते। तच्च भवति एवम्। प्रतिकण्ठार्थललामञ्च इति। तत्र प्रतिकण्ठञ्च अर्थश्च ललामश्च प्रतिकण्ठार्थललामं तत् प्रतिकण्ठार्थललामं द्वितीयान्तं भवति, द्वितीयविभक्तेः एकवचनान्तम् इदं भवति। च इति अव्ययपदं भवति। सम्यक्। अत्र पदोत्तरपदं गृह्णाति इत्यस्मात् सूत्रात् गृह्णाति इति पदं क्रियापदम् अनुवर्तते। तत्प्रत्यनुपूर्वमीपलोमकूलम् इत्यस्मात् तत् इत्यनुवर्तते। ततश्च ठक् औत्सर्गिकः अत्र लभ्यते, प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा एतेषां च अत्र अनुवर्तनं भवति। समीचीनं। ततः मूले पश्यन्तु किं कथयति। एभ्यः गृह्णात्यर्थे ठक् स्यात् कथयति। व्याख्यातारं पश्यन्तु। प्रतिकण्ठ अर्थललाम इत्येतेभ्यः अपि कीदृशेभ्यः द्वितीयान्तेभ्यः यथा तत्प्रत्यनुपूर्वमीवलोम इत्यस्मात् तत् इति द्वितीयान्तम् अत्र अनुवर्तते। अतः तर्हि तत्र क्रमशः उदाहरणानि उच्यन्ते। मूले पश्यन्तु। प्रतिकण्ठं गृह्णाति प्रातिकण्ठिकः इति। तत्र प्रतिकण्ठ इति ग्रन्थविशेषः भवति। ग्रन्थविशेषस्य इदं नाम भवति। तत्र
विभिन्नानां प्रातिपदिकानां पृथक् पृथक् प्रातिपदिकानां प्रतिपदपाठः यस्मिन् ग्रन्थे कृतः भवति तादृशः ग्रन्थः प्रतिकण्ठः इत्युच्यते। नाम प्रतिकण्ठ इति नाम तस्य भवति। तादृशं प्रतिकण्ठं गृह्णाति। कण्ठं कण्ठं प्रति प्रतिकण्ठम् अव्ययीभावः अस्ति तत्र वीप्सायां केन अव्ययं विभक्ति इत्यनेन। अतः प्रतिकण्ठं गृह्णाति इति तत्र विग्रहः भवति। अतः प्रतिकण्ठ इति द्वितीयान्तात् तत्र ठक् प्रत्ययः औत्सर्गिकः भवति। प्रतिकण्ठ ठक् एवं खलु। केन प्रतिकण्ठार्थललामञ्च इत्यनेन। प्रत्ययस्तु ठक् इति औत्सर्गिकः एव। अस्तु तर्हि तदेव प्रतिकण्ठ ठक् ठक ठक् इति वर्तते। ठकारस्य इकादेशः प्रतिकण्ठ इक आदिवृद्धिः कित्वात् प्रातिकण्ठ इक। ततः प्रातिकण्ठ इत्यत्र अन्ते यः अकारः तस्य लोपः प्रातिकण्ठ इक प्रातिकण्ठिक। सुप्रत्ययः सस्य रुक्ते विसर्गे सति प्रातिकण्ठिकः इति रूपं तत्र सिद्धं भवति। सम्यक्। ततः अर्थं गृह्णाति आर्थिकः इति अग्रिमं रूपं। द्वितीयस्य रूपस्य विषये व्याख्यात्र उच्यमानं वर्तते। प्रथमरूपविषयेन उक्तं। कथयति नाम रूपं नाम उदाहरणं। किं कथयति? आर्थिक इति कथयति अर्थं गृह्णाति इत्यर्थः। अर्थशब्दस्य बहवः अर्थाः भवन्ति। युक्तम् अर्थं स्वीकर्तुं शक्नुमः। अतः अर्थं गृह्णाति तत्र अर्थ इत्यस्मात् शब्दात् तद् गृह्णाति इत्यस्मिन् अर्थे ठक् प्रत्ययः भवति। अर्थ ठक् इकादेशः आदिवृद्धिः आर्थ इक एवं खलु। भत्वात् अलोपः आर्थिक। सुप्रत्ययः सस्य ऋत्वे विसर्गे सति आर्थिकः इति रूपं सिद्धं भवति। सम्यक्। ततः लालामिकः व्याख्याता कथयति ललामं चिह्नं। ललामम् इत्यस्य कः अर्थः भवति? चिह्नं। तद् गृह्णाति। अग्रे कथयति कोशप्रामाण्यमपि ददाति लिङ्गं ललामञ्च ललाम च। ललामन् प्रायः नकारान्तोऽपि यं शब्दः वर्तते अकारान्तोऽपि वर्तते। लिङ्गं ललामञ्च ललाम च। तर्हि तद् गृह्णाति। सः कः भवति? लालामिकः। ललामशब्दात् ठकि सति इकादेशे आदिवृद्धौ च कृतायां लालामिक सुप्रत्ययः सस्य ऋत्वे विसर्गे सति लालामिकः इति रूपं तत्र सिद्धं भवति। सम्यक्। ततः तत्र अग्रिमं रूपं भवति। अग्रिमं पदं भवति। क्षन्तव्य अग्रिमं सूत्रं भवति। अस्मिन् सूत्रे एतावान् विचारः सम्पन्नः। अग्रिमं सूत्रमधुना भवति धर्मञ्चरति। धर्मम् इति द्वितीयाविभक्तेः एकवचनान्तं रूपं भवति। चरति इति चरगतिभक्षणयोः इति धातोः लटि प्रथमपुरुषस्य एकवचने रूपं भवति। सम्यक्। प्रकृते तत्प्रत्यनपूर्वमेव कूलम् इत्यस्मात् तत् इत्यनुवर्तते। औत्सर्गिकः ठक् प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा इति सर्वमपि अत्र अनुवर्तते। ततः सूत्रार्थः उच्यते। व्याख्यातारं पश्यन्तु। चरति इत्यर्थे द्वितीयान्तात् धर्मशब्दात् ठग् इत्यर्थः। नाम शब्दः अत्र द्वितीयान्तः धर्मे इत्येव ग्राह्यः इत्येव स्वीकर्तव्यः। तस्मात्
ठक् इति प्रत्ययः भवति। सम्यक्। धर्म ठक्, धर्म इक, धार्म इक, धार्म इक, धार्मिक सुप्रत्ययः सस्य ऋत्वे विसर्गे सति धार्मिकः इति रूपं तत्र भवति सिद्धम्। सम्यक्। अत्र वार्तिकं कथयति अग्रे। अधर्मात् चेति वक्तव्यं। वार्तिकस्य पदच्छेदः एवम्। अधर्मात् पञ्चमी विभक्तेः एकवचनं वर्तते। च इति अव्ययपदं वर्तते। इति इत्यपि अव्ययपदं वर्तते। ततः वक्तव्यम् इति प्रथमान्तम्। नाम अधर्मादपि वक्तव्यं। धर्मं चरति इति तु सत्यं, ठक् विधीयते धर्मिति द्वितीयान्तात्, परन्तु अधर्मं चरति इत्यस्मिन् अर्थे अपि ठक् विधेयः। तत्र आधर्मिकः, अधर्मशब्दात् ठकि सति अधर्म ठक्, अधर्म इक, एवं खलु आदिवृद्धिः। आधर्म इक, मकारोत्तरवर्तिनः अकारस्य यस्य इत्यनेन लोपः। आधर्म इक, आधर्मिक सुप्रत्ययः सस्य ऋत्वे विसर्गे सति आधर्मिकः इति रूपं तत्र सिद्धं भवति। सम्यक्। ततश्च अग्रे उच्यते ग्रहणवता प्रातिपदिकेन तदन्तविधिर्नास्ति इति तदन्त अग्रहणात् अप्राप्ते आरम्भः इति। ग्रहणवता प्रातिपदिकेन तदन्तविधिर्नास्ति, एषा परिभाषा प्रत्ययविधौ प्रतिषेधः। कस्य? तदन्तविधेः। तस्याः परिभाषायाः अनुवादरूपा परिभाषा, तावदेव। संज्ञाप्रकरणे पठितं खलु। समासप्रत्ययविधौ प्रतिषेधः कस्य? येन विधिस्तदन्तस्य इत्यस्य, तस्यैव अनुवादः एषः। ग्रहणवता प्रातिपदिके नाम यत्र साक्षात् प्रातिपदिकं गृहीतं भवति, सूत्रे पठितं वर्तते, तत्र तदन्तविधिर्न भवति। नाम येन विधिस्तदन्तस्य इति न भवति। अत्र किं प्रातिपदिकं गृहीतं? धर्म इति द्वितीयान्त। तस्मात् ठक् भवति, परन्तु तदन्तात् अर्थात् धर्मान्तात् ठक् न भवति। अधर्म इति शब्दः धर्मान्तः न विद्यते, धर्म यस्मिन्, अथवा न धर्मः, अधर्मः। धर्म इति शब्दः अधर्म इति शब्दः धर्मान्तः, अधर्म इति शब्दः धर्मान्त इति कृत्वा प्रकृते अधर्म इति शब्दात् अपि तदन्तात् अर्थात् धर्मान्तादपि अर्थात् अधर्म इत्यस्मादपि तत्र ठक् प्रत्ययः भवतु, तस्य इकादेशः भवतु, आधर्मिकः इति रूपं सिद्धं भवतु, तदर्थम् इदं वार्तिकम् आरब्धं वर्तते। सम्यक्। ततः अग्रे उच्यते प्रतिपथमेति ठंश्च, अग्रिमं सूत्रम्। सम्यक्। तत्र पदच्छेदः एवं प्रतिपथं द्वितीयाविभक्तेः एकवचनान्तं रूपं तद् भवति। एति इणगतौ इति धातोः तत्र लट्लकारे प्रथमपुरुषे एकवचने इदं रूपं भवति। किम्? एति। समीचीनम्। ठंश्च, ठन् इति प्रथमान्तं रूपं प्रथमविभक्तेः एकवचनं भवति। च इति तु अव्ययं भवति। सम्यक्। तत्र तत्प्रत्यनुपूर्वमीपलोमकूलम् इत्यस्मात् तत् इत्यनुवर्तते। सम्यक्। ततः औत्सर्गिकः ठगपि यत्र स्वीक्रियते च ग्रहणसामर्थ्यात्, एतेन ठन्नपि भवति ठगपि भवति। सम्यक्। ततः प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा इतीमानि अपि सर्वाणि अत्र अनुवर्तन्ते। सम्यक्। ततः
सूत्रार्थः द्रष्टव्यः। व्याख्याता कथयति पश्यन्तु। प्रतिपथम् इति अव्ययीभावात्। पन्थानं प्रतिपथम् एवं खलु। अव्ययीभावसमासः अत्र वर्तते। आम्, तर्हि किमुच्यते? प्रतिपथम् इति अव्ययीभावात् एतीत्यर्थे, नाम एति इत्यस्मिन्, एति नाम गच्छति, एणगतौ इति धातुः वर्तते तत्र। एतीत्यर्थे ठन् ठक् च स्यादित्यर्थः। ठनपि भवति, ठगपि भवति इति अस्य सूत्रस्य अर्थः भवति। अपि च कीदृशात्? द्वितीयान्तात् इत्यपि समर्थव्यम्। समीचीनम्। अग्रे कथयति प्रतिपथमिति लक्षणेनाभिवृत्याभिमुख्ये इति अव्ययीभावः। तत्सूत्रं पूर्वं पठितम्। अतः प्रतिपथम् इत्यस्य अर्थबोधाय अपि अस्माकं क्लेशो न स्यात्। अव्ययीभावो वर्तते। ततः कथयति तत्र अव्ययीभावे प्रतिपथिन् इति इत्यस्मात् ऋक्पूरब्धूः पथामानक्षे एतेन सूत्रेण समासान्तः अ इति प्रत्ययः भवति। प्रतिपथ इति रूपं सिद्धं भवति। अप्रत्यये सति टेर् लोपे च सति प्रतिपथ अप्रतिपथ इति रूपं सिद्ध्यति। सम्यक्। अस्मात् अस्माभिः ठनि ठकि च रूपाणि रूपे द्वे साधनीये वर्तते। तर्हि कथं? तत्र मूले एव विग्रहं कृत्वा प्रदत्तं वर्तते। किं? प्रतिपथमेति नाम प्रतिपथं यः गच्छति, प्रतिपथं नाम प्रत्येकं मार्गं प्रति अपि यः गच्छति सः प्रतिपथिकः अपि भवति, प्रातिपथिकः अपि भवति। प्रतिपथशब्दात् ठन् प्रत्यये सति ठस्य इकादेशे अलोपे सति प्रतिपथ इक प्रतिपथिक सुप्रत्ययः सस्य ऋत्विसर्गे सति प्रतिपथिकः इति रूपं सिद्धं भवति। ठकि प्रतिपथिन् इत्यस्मात् तद् पूर्वदेव इकादेशः सर्वो भवति, परन्तु कित्वात् आदिवृद्धिरपि भवति। प्रातिपथ इक प्रातिपथिक इदमपि रूपं भवति इत्यर्थः। एवं खलु। ततः अस्मिन् सूत्रे एतावानेव विशेषः। इदमेव उदाहरणमत्र भवति। अग्रिमं सूत्रम् अधुना वयं पठामः। अग्रिमं सूत्रं वर्तते समवायान् समवैति इति। तत्र समवायान् इति प्रथमं पदं भवति। समवैति इति द्वितीयं क्रियापदं भवति। समवायान् इति द्वितीया विभक्तेः बहुवचनान्तं भवति। समवायः, समवायौ, समवायान्। सम्यक्। समवैति इति सम अपि च अव इति उपसर्गद्वयपूर्वकात् इणगतौ इति धातोः लटि प्रथमपुरुषस्य एकवचने रूपं भवति। सम्यक्। तत्प्रत्यनुपूर्वमीपरोमकूलम् इत्यस्मात् सूत्रात् अत्र तत् इत्यनुवर्तते। औत्सर्गिकः ठक् प्रत्ययः परश्च ज्ञाप्रातिपदिकात् समर्थानां प्रथमाद्वा इत्येते सर्वेपि अत्र अनुवर्तन्ते। सम्यक्। ततः अत्र सूत्रार्थः कर्तव्यः। व्याख्यातारं पश्यन्तु। द्वितीयान्तेभ्यः समवायवाचिशब्देभ्यः समवायवाचकाः शब्दाः अत्र विवक्षिताः, समवायशब्दोऽपि विवक्षितः इति कृत्वा समवायाम् इति बहुवचनं प्रयुक्तम्। अन्यथा समवायशब्दादेव यदि प्रत्ययः विवक्षितः अभविष्यत् तर्हि तु समवायात् समवैति इत्येव कथयति स्म। एवं खलु। तर्हि तत्र किं कथयति चेत् पुनः पश्यन्तु सूत्रार्थं। द्वितीयान्तेभ्यः समवायवाचिशब्देभ्यः समवैति इत्यर्थे ठगित्यर्थः। समवैति इत्यस्मिन् अर्थे ठक् प्रत्ययो भवति इति। समवेति अर्थात् सम्मिलितः भवति इत्यर्थः।
एवं खलु। तदेव कथयन्नस्ति अग्रे व्याख्याता बहुवचनात् तदर्थवाचिशब्दग्रहणम् इति। एवं खलु। नाम बहुवचनं समवायान् इति खलु प्रयुक्तम्, अतः तदर्थवाचकानां शब्दानामपि ग्रहणमत्र भविष्यति इति भावः। अग्रे उच्यते समवैति मेलयति इत्यर्थः, अथवा सम्मिलितो भवति इति वा अर्थः समवैति इत्यस्य। सम्यक् उदाह्रियते। सामवायिकः मूले कथं विग्रहः? समवायं समवेति। समवायः नाम समूहविशेषः अर्थः अथवा सभा। तत्र समवैति अर्थात् तत्र आगत्य सम्मिलितो भवति, सः सामवायिकः भवति। तर्हि तत्र समवाय इत्यस्मात् शब्दात् समवायान् समवैति इत्यनेन सूत्रेण ठक् भवति। ठकः ठस्य इकादेशः समवाय इक आदिवृद्धिः सामवाय इक यकारोत्तरवर्तिनः अकारस्य लोपः सामवाय् इक सामवायिक सुप्रत्ययः सस्यरुत्तविसर्गे सति सामवायिकः इति रूपं तत्र भवति सिद्धम्। एवमेव समूहशब्दादपि ठकि सति सामूहिकः समूहान् समवैति। समूह ठक् समूह इक आदिवृद्धि सामूह इक अलोपः सामूह इक सामूहिक सुप्रत्ययः सस्यरुत्तविसर्गे सति सामूहिकः इति रूपं तत्र सिद्धं भवति। समीचीनम्। एतावान् विशेषः अस्मिन् सूत्रे वर्तते। इदानीं वयम् अग्रिमं सूत्रं पश्यामः। अग्रिमं च सूत्रं वर्तते एवं। कथं? परिषदोऽण्यः इति। तत्र परिषदः इति परिषद् शब्दस्य परिषद् इति शब्दस्य पञ्चम्यन्तं रूपं भवति। ण्यः इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। तत्र समवायान् समवैति इत्यस्मात् सूत्रात् समवैति इति पदस्य अनुवर्तनं भवति। तत्प्रत्यनुपूर्वमीपलोमकूलम् इत्यस्मात् द्वितीयावाचकं तत् इति पदम् अनुवर्तते, यथा पूर्वसूत्रेषु सर्वत्र दृष्टमेव। ततः तत्र प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा इत्येते अपि अनुवर्तन्ते। औत्सर्गिकस्य ठकः अयम् अपवादः ण्यप्रत्ययः। सूत्रार्थः द्रष्टव्यः। कथयति पश्यन्तु। द्वितीयान्तात् परिषत् शब्दात्, परिषद् इति शब्दः कीदृशः? द्वितीयान्तः। तस्मात् समवैति इत्यर्थे, नाम समवैति इत्यस्मिन् अर्थे ठगपवादः ण्य इत्यर्थः। ठकः अपवादः ण्य इति प्रत्ययो भवति इत्यर्थः। समीचीनम्। अतः तत्र उदाह्रियते। किं? पश्यन्तु। पारिषद्यः। कथं विग्रहः? परिषदं समवैति, नाम परिषदि सम्मिलितो भवति। एवं खलु। परिषदं समवैति पारिषद्यः इति। तत्र परिषद् इति शब्दात् ण्यप्रत्ययः, ण्य इत्यस्य य अवशिष्यते। णित् अस्ति एषः इति कृत्वा तद्धितेषु चामादेः इत्यनेन आदिवृद्धिः भवति। पारिषद् या मेलनेन पारिषद्य, ततः सुप्रत्ययः सस्यरुत्तविसर्गे च सति पारिषद्यः इति रूपं सिद्धं भवति। समीचीनम्। इति एतावानेव विशेषः अस्मिन् सूत्रे वर्तते। अग्रिमं सूत्रं प्रविशामः। अग्रिमं
एवं सूत्रं भवति सेनाया वा इति। तत्र सेनायाः इति पञ्चम्यन्तं पदं भवति। सेना इति शब्दस्य वा इति अव्ययपदं भवति। परिषदोण्यः इत्यस्मात् सूत्रात् अण्यः इत्यनुवर्तते। ततः समवायान् समवैति इत्यस्मात् सूत्रात् समवैति इति अनुवर्तते। अपि च तत्र तत्प्रत्यनुपूर्वमेकलोमकूलम् इत्यस्मात् सूत्रात् तत् इति द्वितीयान्तम् अनुवर्तते, द्वितीयाद्योतकं। ततः प्रत्ययः परश्च ज्ञाप्रातिपदिकाः तद्धिताः समर्थानां प्रथमाद्वा इत्येतेषामपि अत्र अनुवर्तनं भवति। ततः सूत्रार्थः द्रष्टव्यः। कथयति णिः स्यादिति मूले पश्यन्तु। णिः स्यात् व्याख्याता कथयति शेषपूर्णमिदं, नाम इदं शेषपूर्णं वर्तते। अग्रे कथयति द्वितीयान्तात् सेनाशब्दात्, सेनाशब्दः कीदृशः? द्वितीयान्तः। समवैतीत्यर्थे, एवं खलु, मेलयति, सम्मेलयति अथवा सम्मिलितो भवति इत्यस्मिन् अर्थे अण्यः वा स्यात्, नाम अण्यप्रत्ययः विकल्पेन भवति इति अर्थः, इति सूत्रस्य अर्थः। अतः अण्यप्रत्ययः एकस्मिन् पक्षे भवति, अपरस्मिन् पक्षे ठक् प्रत्ययः अत्र भवति इत्यर्थः। सम्यक्। अतः तत्र रूपद्वयं सिद्ध्यति, सैन्याः इति सैनिकाः इति च। तत्र सेनां मेलयन्ति इत्यर्थः अनयोः शब्दयोः, सैन्याः सैनिकाः। तत्र सेनाशब्दात् अण्यप्रत्यये सति सेना य आदिवृद्धिः, सैना य, यस्य चेत्यनेन आकारलोपः, सैन य, सैन्य, बहुवचने सैन्याः। औत्सर्गिके ठकि सति सेना ठक्, सेना ठ, सेना इक, सैना इक, सैन इक, सैनिक, जसि अर्थात् बहुवचने सैनिकाः इति रूपं सिद्धं भवति। एवं किल? इति एतावान् विशेषः अस्मिन् सूत्रे वर्तते। इदानीम् अग्रिमं सूत्रमत्र पठ्यते। संज्ञायां ललाटकुक्कुट्यौ पश्यति इत्यस्ति। तत्र संज्ञायाम् इति सप्तमी विभक्तेः एकवचनं भवति। संज्ञा इति आकारान्तस्त्रीलिङ्गशब्दस्य। ललाटकुक्कुट्यौ इति प्रथमाविभक्तेः द्विवचनान्तं रूपं भवति। पश्यति, पश्यति इति दृश् धातोः लट्लकारे प्रथमपुरुषे एकवचने च रूपं भवति, क्रियापदं भवति, क्रियापदरूपं भवति। ललाटश्च कुक्कुटी च, ललाटकुक्कुट्यौ। समीचीनं। ततः नाम इति विग्रहः, अत्र इतरेतरयोगद्वन्द्वः भवति इति। तत्प्रत्यनुपूर्वमेपलोमकूलम् इत्यस्मात् सूत्रात् तत् इति द्वितीयान्तम् अनुवर्तते, द्वितीयाबोधकम्। औत्सर्गिकः ठक्, प्रत्ययः परश्च ज्ञाप्रातिपदिकाः तद्धिताः समर्थानां प्रथमाद्वा एते च अत्र अनुवर्तन्ते। तत्र सूत्रार्थः उच्यते ललाटकुक्कुटी शब्दाभ्यां, ललाट इति शब्दात् कुक्कुटी इति शब्दात् च, तत्रापि कीदृशाभ्यां? द्वितीयान्ताभ्यां। पश्यति इत्यर्थे, अर्थात् ललाटं पश्यति, कुक्कुटीं पश्यति इत्यस्मिन् अर्थे ठक् स्यात् संज्ञायाम् इत्यर्थः। संज्ञायां गम्यमानायां ठक् प्रत्ययो भवति इति। अत्र उच्यते संज्ञा अर्थात् रूढिः, न त्वाधुनिकः सङ्केतः। आधुनिकः सङ्केतः अत्र संज्ञाशब्देन न गृह्यते, रूढिः।
रूढिः नाम परम्परा, एवं खलु। अतः तादृश अर्थे गम्यमाने नाम संज्ञायाः रूढ्यर्थं पुरस्कृत्य प्रकृते तत्र ललाटशब्दात् कुक्कुटिशब्दात् च द्वितीयान्तात् ठक् प्रत्ययो भवति इत्यर्थः। समीचीनं। तत्र उच्यते प्रथमः तत्र प्रयोगः, उदाहरणमुच्यते। मूले पश्यन्तु, ललाटं पश्यति लालाटिकः सेवकः इति। नाम यः ललाटं पश्यति सः सेवकः लालाटिकः भवति। ललाटशब्दः तत्र तदेव ठक् प्रत्ययः भवति। इकादेशः आदिवृद्धिः लालाट इक, टकारोत्तरवर्तिनः अकारस्य लोपः लालाट् इक, लालाटिक सुप्रत्ययः सस्यऋत्वे विसर्गे च सति लालाटिकः इति रूपं सिद्धं भवति। समीचीनम्। तत्र कथयति, दूरे स्थित्वा प्रभोर्ललाटं पश्यति, न तु कार्ये प्रवर्तते इत्यर्थः। नाम तादृशः सेवकः स्वामिना किमपि कार्यमुच्यते तन्न करोति, परं दूरे स्थित्वा कार्यात् आत्मनः व्यापारम् अपाकृत्य अथवा कार्ये आत्मानम् अव्यापारीकृत्य एवं खलु, केवलं ललाटं पश्येत् धूर्तः, कार्ये प्रवृत्तः न भवति, सः लालाटिकः सेवकः। सेवकः एव न, अन्योपि भवितुमर्हति। तदेव तत्र अमरकोशस्य उदाहरणमपि ददाति। लालाटिकः प्रभोर्भालदर्शी कार्याक्षमश्च यः प्रभोः नाम स्वामिनः भालम् एव पश्यति, मस्तकमेव पश्यति, कार्यं तु न करोति, कार्ये तु अक्षमः भवति, सः लालाटिको भवति इत्यर्थः। एवमेव कौक्कुटिकः इति। तत्र कुक्कुटीशब्दस्य अर्थं कथयति, तत्र विशेषः कश्चन वर्तते। मूले पश्यन्तु, कुक्कुटीशब्देन तत्पादार्हः स्वल्पदेशः लक्ष्यते इति। एवं खलु। नाम लक्षणया, एतत् लक्षणया उपचारात्, नाम कुक्कुटी इति शब्देन अत्र कुक्कुटी यद्यपि कुक्कुटुशब्दस्य स्त्रीलिङ्गे कुक्कुटी इति भवति, परन्तु कुक्कुटी इत्यनेन अत्र किं ग्राह्यं, लक्षणया कः अर्थः ग्राह्यः इति चेत् कथयति, तत्पादार्हः नाम कुक्कुटी यस्मिन् पातं करोति अथवा उत्पातं करोति, यस्मिन् देशे, तादृशस्वल्पदेशः लक्ष्यते। अर्थात् कुक्कुटी डयनमपि करोति, सत्यं, परन्तु अत्यल्पस्य भूभागस्य कूर्दनं कृत्वापि अतिक्रमणं करोति, अर्थात् कूर्दनं कृत्वापि अग्रे अग्रे गच्छति। एवं खलु। एकहस्तमितं कूर्दनं कृत्वा अग्रे गच्छति कदाचित् कुक्कुटी, तावन्मितः मार्गः अथवा देशविशेषः नाम मार्गविशेषः अत्र लक्ष्यते। नाम कुक्कुटी शब्देन अत्र उच्यते लक्षणया, उपचारेण, उपचारात्। तर्हि तत्र उदाह्रियते, पश्यन्तु मूले, कौक्कुटिको भिक्षुः। अयं भिक्षुः कौक्कुटिकः वर्तते। कथं विग्रहः? तत्र कुक्कुटीं पश्यति तर्हि कुक्कुटीं पश्यति इत्यस्य नायमर्थः यत् या कुक्कुटी अस्ति तां पश्यति न, कुक्कुटी स्वल्पं देशं कूर्दयित्वा, स्वल्पं भूभागविशेषं कूर्दित्वा अग्रे यावत् गच्छति तावत् पर्यन्तं देशम् एव अग्रे पश्यन् एषः भिक्षुः अर्थात् सन्यासी ब्रह्मचारी अग्रे चलति, तावान् सः संयमी वर्तते इत्यर्थः।
व्याख्याता कथयति कुक्कुटीपतनार्हदेशं पश्यति इत्यर्थः। नाम तद् भिक्षुकाणाम् अथवा सन्न्यासिनः भिक्षवः भवन्ति खलु, स्वयं धान्योत्पादनम् अथवा तत्र धान्यक्रयणादिकं कृत्वा सञ्चयं न कुर्वन्ति। यावदपेक्षितं भिक्षया याचनां कृत्वा खादित्वा लोकोपकाराय जीवन्ति, लोकोपकारं कुर्वन्ति। तेषां तत्र निग्रहक्षमता तथा भवति, यतः ते स्वकीयां दृष्टिं भूमौ तावतीमेव स्थापयन्ति। आधुनिकभाषया कथनीयं चेत् 1 फीट् अथवा 2 फीट् तावदेव कुक्कुटी तावदेव कूर्दनं कुर्वन्ति, तावत्पर्यन्तं भागमेव ते पश्यन्ति, ततः ऊर्ध्वमेव न पश्यन्ति। कुतः? इन्द्रियाणि चक्षुरादीनि इन्द्रियाणि विषयासक्तानि यथा न स्युः लोके, तान् विषयान् दृष्ट्वा तथा संयमिनः भवन्ति। अतः कौक्कुटिकः भिक्षुः इति विशिष्टम् इदम् उदाहरणम् अत्र भवति। समीचीनम् इति एतावानेव विशेषः अस्मिन् सूत्रे भवति। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रिमं च सूत्रं भवति एवं, तस्य धर्म्यम् इति। तत्र तस्य इति षष्ठीविभक्तेः एकवचनं भवति। तद् इति दकारान्तस्य सर्वनामशब्दस्य धर्म्यम् इति प्रथमाविभक्तेः एकवचनान्तं भवति। तत्र धर्म्यम् इत्यस्य अर्थं कथयति व्याख्याता। पश्यन्तु, धर्मादनपेतं धर्म्यम् इति। धर्मात् अनपेतं, नाम धर्मात् यत् अपेतं न भवति, अनपेतं भवति। नाम धर्मात् भिन्नं पृथक् न भवति। धार्मिके मार्गे एव यद् भवति ततः पृथक् न भवति, धर्मयुक्तम् एव भवति यत्, तद् धर्म्यम् इत्युच्यते। अत्र धर्म इति शब्दात् अग्रे आगमिष्यति सूत्रं, धर्मादनपेतम् इत्यनेन सूत्रेण यत् इति प्रत्ययः विधीयते। धर्म य भत्वात् मकारोत्तरवर्तिनः अकारलोपः भवति। धर्म य, धर्म्य सुप्रत्ययः अं पूर्वरूपादिकं विधाय धर्म्यम् इति रूपं सिद्धं भवति। तदेव अतः एतादृशीं व्युत्पत्तिं कथयन्नस्ति। किं? धर्मादनपेतं धर्म्यम् आचरितुं योग्यमित्यर्थः। आचरितुं यद्योग्यं भवति तद्धर्म्यम् उदाहरति। तत्र सूत्रार्थमादौ कथयति, धर्म्यम् इत्यस्मिन् अर्थे षष्ठ्यन्तात् ठगित्यर्थः। अधुना तत् द्वितीयान्तस्य अनुवर्तनं न भवति। अतः कुतः एतत् तस्य इति षष्ठ्यन्तस्य आरम्भः अत्र जातः वर्तते। अतः षष्ठ्यन्तात् तत्र ठक् प्रत्ययः भवति तस्य धर्म्यम् इत्यस्मिन् अर्थे। सम्यक् तत्र उदाह्रियते। मूले पश्यन्तु, धर्म्यं माहिषम्। तत्र कथं विग्रहः इति चेत्, महिष्याः धर्म्यं यद्भवति तद् माहिषं भवति। क्षन्तव्यः अहं तु अग्रे गतवान्, नैव पृष्ठे किमस्ति उदाहरणम्। आपणस्य धर्म्यम् आपणिकम् इति। मया तु अग्रिमं सूत्रं प्रति एव गतमासीत्। आपणस्य धर्म्यम् आपणिकं। तत्र आपण इत्यस्मात् शब्दात् औत्सर्गिकः ठक् भवति। अतः एतत् सूत्रं प्रति ठक् प्रत्ययः परश्च ज्ञा प्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा इति एतत् सर्वमपि अनुवर्तते। सम्यक्। अतः आपणशब्दात् ठक् इकादेशः पर्जन्यवल्लक्षणप्रवृत्त्या आदिवृद्धिः, णकारोत्तरवर्तिनः अकारस्य लोपः, आपण इक आपणिक सुप्रत्ययः सस्यऋत्वविसर्गे सति आपणिकः इति रूपं भवति सिद्धम्। समीचीनम्। ततः तत्र अन्यान् अपि शब्दान् वयं वक्तुं शक्नुमः अत्र अपवादान् विहाय।
यथा अग्रे अण् इति अपवादः आरभ्यमाणः वर्तते। सूत्रम् अस्ति अण्महिष्यादिभ्यः। अण् इति प्रथमान्तं, महिष्यादिभ्यः इति षष्ठ्यन्तं। महिषी आदिः येषां ते महिष्यादयः, तेभ्यः महिष्यादिभ्यः पञ्चम्यन्तं भवति, पञ्चमीविभक्तेः बहुवचनान्तम् इति उक्तमेव। तस्य धर्म्यम् इति समग्रं सूत्रमत्र अनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिका तद्धिताः समर्थानां प्रथमाद्वा इति सर्वमपि अत्र अनुवर्तते। व्याख्यातारं पश्यन्तु, सूत्रार्थं कथयति। षष्ठ्यन्तेभ्यः धर्म्यम् इत्यर्थे इति शेषः। मूले तत्र तत्र शेषपूर्णेन सूत्रं नैव, सूत्रार्थः मूलेऽपि नोक्तः। तदेव सूत्रार्थः स्पष्टः एव। षष्ठ्यन्तात् षष्ठ्यन्तेभ्यः महिष्यादिगणपठितेभ्यः शब्देभ्यः तस्य धर्म्यम् इत्यस्मिन् अर्थे अण् इति प्रत्ययो भवति इत्यर्थः। समीचीनम्। एवञ्च महिष्यादिगणे के शब्दाः पठिताः वर्तन्ते, अतः महिषीगणः एकवारं द्रष्टव्यः। स च एवं महिषी, प्रजापति, प्रजावती, प्रलेपिका, विलेपिका, अनुलेपिका, पुरोहिता, मणिपाली, अनुवारका, अनुचारका, होतृ, यजमान इति एतावन्तः शब्दाः अत्र सन्ति पठिताः। समीचीनम्। उदाह्रियते महिष्याः धर्म्यं माहिषम्। महिषी या भवति सा तु पशुः भवति, तस्याः कः धर्मः इति भवतां बुद्धौ जायेत कदाचित् विचारः। परन्तु महिषी शब्दस्य अन्येपि अर्थाः बहवः भवन्ति। राज्ञी इत्यपि अर्थः भवति। अन्यान् अर्थांश्च ज्ञातुं कोशोऽपि द्रष्टव्यः। अस्तु, तर्हि महिष्याः धर्म्यं माहिष्यं, तत्र महिषी इति शब्दात् औत्सर्गिकः ठक् प्राप्तः तस्य धर्म्यम् इत्यस्मिन् अर्थे, परन्तु तं प्रबाध्य अण् इति प्रत्ययः भवति। महिषी अण् आदिवृद्धिः। माहिषी अ भत्वात् ईलोपः। माहिष अ माहिष सु अं पूर्वरूपं च विधाय माहिषम् इति रूपं वयं प्राप्नुमः। समीचीनम्। ततः तत्र द्वितीयमपि उदाहरणं दत्तं। यजमान इति अपि शब्दः तत्र वर्तते खलु। याजमानम् इति कथयन्नस्ति, परन्तु अन्तिमः शब्दः अस्ति महिष्यादिगणे यजमान इति। सम्यक्। तर्हि यजमानस्य धर्म्यं याजमानम्, अत्रापि यजमान इति शब्दात् षष्ठ्यन्तात् अण् भवति। अणि सति आदिवृद्धौ च सति याजमान याजमान सु अं पूर्वरूपादिकं विधाय याजमानम् इति रूपं सिद्धं भवति। सम्यक्। ततः अग्रिमं सूत्रम् अत्र पठामः। अण्महिष्यादिभ्यः इत्यत्र एतावानेव विशेषः। अग्रिमं सूत्रं भवति एवं। ऋतो तत्र ऋतः इति एकं पदं भवति, पञ्चम्यन्तं। ऋत् इति शब्दस्य पञ्चमीविभक्तेः एकवचनं भवति। ऐ ऐ इति प्रथमाविभक्तेः एकवचनान्तं भवति। सम्यक्। अत्र तस्य धर्म्यम् इति समग्रं सूत्रमनुवर्तते। तत् प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा एते च सर्वेपि अत्र अनुवर्तन्ते। ततः तत्र उदाह्रियते, नाम आदौ सूत्रार्थः द्रष्टव्यः। व्याख्यातारं पश्यन्तु किं कथयति। ऋदन्तात् षष्ठ्यन्तात्, नाम षष्ठ्यन्तं पदं तादृशं यस्य प्रातिपदिकं ऋवर्णान्तं भवति, ऋकारान्तं भवति। तादृशात् ऋकारान्तात्
तत्र तस्य धर्म्यम् इत्यस्मिन् अर्थे ऐ इति प्रत्ययः भवति। सम्यक्। ठकः एव अपवादः, ऐ एषः। सम्यक् उदाह्रियते। तत्र मूले यातुर्धर्म्यं यात्रम् एवं खलु। याता अर्थात् यात्रां करोति यः। यातृ इति ऋ वर्णान्तः अत्र मूलशब्दः भवति। तस्मात् षष्ठ्यन्तात् अत्र ऐ इति प्रत्ययः भवति। यातृ ऐ पर्जन्यवल्लक्षणप्रवृत्त्यादिवृद्धिः यातृ अ ऋवर्णस्य स्थाने इको यणचित्यनेन रेफः यात् ऋ आ यात्रा सु अम्पूर्वरूपं यात्रम् इति रूपं सिद्धं भवति। सम्यक्। अत्र वार्तिकं कथयति नराच्चेति वक्तव्यम् इति। नरात् इति पञ्चमी विभक्तेः एकवचनान्तं रूपं भवति। च इति अव्ययपदं भवति। इति इत्यपि अव्ययपदं भवति। वक्तव्यमिति प्रथमान्तं। नर इति शब्दादपि ऐ इति प्रत्ययः वक्तव्यः तस्य धर्म्यम् इत्यस्मिन् अर्थे। सम्यक् उदाह्रियते नरस्य धर्म्या नारी। तर्हि नर इति शब्दात् ऐ प्रत्ययः नर ऐ आदिवृद्धिः नार अ रेफोत्तरवर्तिनः अकारस्य लोपः नार अ नार ततः तत्र टिड्ढाणैन्द्वयसज इत्यनेन ङीप् भवति। तदेव व्याख्याता कथयन् अस्ति अयं तत्त्वात् ङीप् इति भावः। अतः नार ई रेफोत्तरवर्तिनः अकारस्य लोपः नार ई नारी सुप्रत्ययः तस्य हल्ङ्यादिना लोपः नारी इति रूपं तत्र सिद्धं भवति। समीचीनम्। ततः तत्र अग्रे वार्तिकान्तरं विशसितुरिड्लोपश्चाञ्च वक्तव्यः। वार्तिकस्य पदच्छेदः एवं भवति विशसितुः विशसितुः शसितुः तत्र वि उपसर्गपूर्वक शसधातोः तृजन्तं रूपं भवति विशसितृ इति विशसितृ इति शब्दस्य पञ्चम्यन्तं भवति। किम् आम् षष्ठ्यन्तम् अस्ति अत्र विशसितुः इति यथा मातुः पितुः भ्रातुः इति वत् विशसितृ इति शब्दस्य पञ्चम्यन्तम् अथवा षष्ठ्यन्तम् अस्ति इति भाति द्रष्टव्यं। विशसितुः इड् लोपश्च इटः लोपः इड् लोपः प्रथमान्तम् इड् लोपः च इति अव्ययपदम् ऐ इति प्रथमान्तं च पुनः अव्ययपदं वक्तव्यः इति प्रथमान्तं। कोऽर्थः अस्य वार्तिकस्य इति चेत् तदेव तत्र विशसितृ इति शब्दात् तस्य धर्म्यम् इत्यस्मिन् अर्थे ऐ प्रत्ययः वक्तव्यः। सम्यक्। ऐ प्रत्यये सति तत्र इटः लोपः अपि वक्तव्यः। यद्यपि ऐ प्रत्ययस्तु ऋतोञ् इत्यनेन एव सिद्धः परन्तु इट् इत्यस्यापि लोपः तत्र वक्तव्यः। एवं खलु। परन्तु आम् ऋतोञ् इत्यनेन न सिद्धः ऐ। कुतः? यतः ऋकारान्तात् उच्यते ऋकारान्तान्तान्नोच्यते तदेव तदन्तविधेः बाधनाय विशसितुः इति उच्यते। विशसितुः इति ऋकारान्तान्त शब्दः वर्तते। ऋकारान्तं तु विशस्तृ
विषस्त्रि इति शब्दः कस्य अन्ते क्षन्तव्यः, ऋकारान्तशब्दस्तु शसितृ। शसितृ इति शब्दः कस्य अन्ते? विषसितृ इत्यस्य अन्ते वर्तते। सम्यक्। अतः ऐं प्रत्ययः अपि एतेन वार्तिकेन वक्तव्यः। अपि च इटः लोपः अपि वक्तव्यः। इट् क्व वर्तते? शसधातोः त्रिच् कुर्मः खलु, त्रिचं कुर्मः खलु, शस् त्रिच्। ततः आर्धधातुकस्य इडबलादेः इत्यनेन इडागमः भवति। शस् ईतृ, शसितृ इति रूपं सिद्धं भवति। वि उपसर्गं योजयामश्चेत् विषसितृ इति रूपं सिद्धं भवति ऋकारान्तः। एवं किल? तर्हि तत्र उदाह्रियते विषसितुः धर्म्यं वैशस्त्रम्। विषसिता कः भवति? यः शासनं करोति, विशिष्टतया शासनं यः करोति, तस्य धर्म्यं वैशस्त्रम् इति भवति। तर्हि विषस्तृ इति शब्दात् ऐं प्रत्ययः। सम्यक्। अपि च विषसितृ इति शब्दे यः इट् श्रूयते, सकारानन्तरं यः इकारः इटः सकाशात् यः लब्धः, तस्यापि लोपः भवति। तर्हि का स्थितिः जायते? विषसृ अ आदिवृद्धि, वैशस्तृ अ यण द्वारा ऋवर्णस्य स्थाने रवर्णः आगच्छति। वैशस्तृ अ वैशस्त्र सु अं पूर्वरूपादिकं च विधाय वैशस्त्रम् इति रूपं तत्र सिद्धं भवति। सम्यक्। तद् व्याख्यात्रापि वार्तिकस्य अर्थः उक्तः आसीत्। विषसितृशब्दात् ऐं इटो लोपः इकारस्य ऋकारस्य यणि आदिवृद्धिः। नाम अर्थस्तु न उक्तः, प्रक्रिया उक्ता तावदेव। विषस्त्रिशब्दात् ऐं नाम ऐं परतः इटः लोपः भवति, ऋकारस्य च यणि नाम यणसन्धौ ऋवर्णस्य रेफे च सति आदिवृद्धिः भवति, वैशस्त्रम् इति रूपं भवति इत्यर्थः। समीचीनम्। अग्रे वार्तिकमस्ति विभाजयितुर्निलोपश्चाञ्च वाच्यः। विभाजयितृ इति शब्दस्य षष्ठ्यन्तं पदं। णिलोपः, णेर्लोपः णिलोपः प्रथमान्तं पदं, षष्ठीतत्पुरुषसमासः वर्तते। च इति अव्ययपदम्, ऐं इति प्रथमान्तं, च इति अव्ययपदं, वाच्यः इति प्रथमान्तं। सम्यक्। वार्तिकस्य कः अर्थः? नाम विभाजयितृ इति यः शब्दः, उपसर्गपूर्वक भजधातोः, तत्रापि कीदृशात् भजधातोः? अणिजन्तात् भजधातोः त्रिजन्तः प्रयोगः एषः, विभाजयितृ इति। तस्मात् ऐं प्रत्ययः वक्तव्यः सत्यं, परन्तु णेर्लोपः अपि वक्तव्यः। भजति भाजयति अथवा विभजति विभाजयति, एवं खलु णिजन्त व्यत्यासः ज्ञायते खलु, पठति पाठयति इति तद्वत्। तस्य त्रिजन्तः प्रयोगः, नाम णिजन्तात् त्रिजन्तः अस्ति एषः शब्दः। कः? विभाजयितृ इति। तर्हि विभाजयितुः धर्म्यं वैभाजित्रम् इति भवति। तर्हि मूलशब्दः अत्र कः? वैभाजयितृ इति शब्दः वर्तते अत्र मूलशब्दः। तद् व्याख्याता कथयति विभाजयितृशब्दात् ऐं णिलोपः। तर्हि विभाजयितृ ऐं, एवं खलु। तत्र विभाजयितुर्निलोपश्चाञ्च वाच्यः इत्यनेन वार्तिकेन ऐं प्रत्ययः णि प्रत्ययस्य सकाशात् यः इकारः लब्धः वर्तते तस्यापि लोपः भवति, एवं खलु। का स्थितिः जायते? वैभाज् तृ अ, एवं खलु। यदा इकारस्य लोपः जातः तदा यकारोपि न तिष्ठति तत्र इत्यपि स्मर्तव्यम्। विभाजयितृ इति खलु लब्धम्। यतोहि एषः यः यकारः अत्र श्रूयमाणः वर्तते सः तद् विभाजि इत्यस्य गुणानन्तरं, वस्तुतः णिजन्तः धातुः कः भवति? विभाजि, तदनन्तरं त्रिच् प्रत्ययः क्रियते।
एवं खलु? विभाजितनन्तरम् एकारादेशः क्रियते, इडागमः भवति, विभाजि इतृ, विभाजि इत्यत्र यः णिच् भवति तस्य एकारादेशः गुणः भवति, विभाजे इत्र, तदनन्तरम् अयादेशः भवति, विभाजयितृ इति शब्दः सिद्धः भवति। एतेन णिचः लोपः यदि कृतः तर्हि विभाज इति तावदेव तत्र अवशिष्यते। इट् तु तथैव स्थास्यति। विभाज इतृ इति स्थितौ विभाजितृ इति मूलशब्दः अत्र सिद्धः भवति। तस्मात् ऐ आदिवृद्धिः, वैभाजितृ अ इको एण्चित्यनेन रुवर्णस्य स्थाने रेफः, वैभाजितृ अवैभाजित्र, सुप्रत्ययः अं पूर्वरूपं च विधाय वैभाजित्रम् इति रूपं तत्र सिद्धं भवति इति एतावान् विशेषः अस्मिन् वार्तिके वर्तते। एवञ्च अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं क्रियते मुनित्रयं नमस्कृत्य, उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च प्रकरणस्यास्य अथवा ठगधिकारप्रकरणस्यास्य तत्र अष्टमः पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।